श्री सरस्वती नमः। अहो प्रत्युषोत्थाय श्री भगवानुवाच पूर्वभूतपश्चात् अश्वत्थं प्राहुरव्ययं दत्ताशिष्य पर्णानि यस्तं समेतवे अदश्यवर्धं प्रस्ताद्यस्य शाखा पुनः प्रभुताभिषेकमाला ततश्रमूलानि प्रसङ्गतानि कर्माणि वन्देति मनुष्यलोके नरभूतमस्ये ततो कलक्ष्यते शान्तो नते न सन्तरिष्मा अश्वत्थमेनं सुविरूढमूलम् असंप्रशस्तेन द्वैयतित्वं ततो पदं तत् परिमार्गितव्यं यस्मिन् तदावर्तन्ति भूतं तमेव सत्यं पुरुषं प्रवृत्ति यतो प्रबुद्धि तस्मात् पुरात् मोहात् संसदोषम् अज्ञानविद्याप्लुतकामं वन्दे मुक्तासुखदुःखसन्ने तज्जन्मूढापदमौभयं न तद्भासते सूर्यो शाम्पो न माधवो यद्गत्वानि निवर्तन्ते तत्तामं परममहम् अमेवांश जीवलोके जीवभूतसनातनं मनःष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापुत्रामतीश्वरं योऽयेतानि संयाति वायुर्गन्धानि वाश्रयं श्रोत्रं चक्षुस्पर्शनं च रसनं ध्यानमेव अधिष्ठाय मनश्चाय विषयानुपसेवते पुत्रान्तं सिद्धं वापि बुद्धानुवागुणात्मकं विगुणानां पश्यन्ति पश्यन्तीनानुचक्षुषं यतन्तोऽपि नश्चेन पश्यन्त्यात्मं नमस्कृतं यतन्तोऽपि प्रात्मानं नयनं पश्यन्त्यदेवं यदादित्यगतं तेजो जगद्भासते यच्चन्द्रमसि यच्चावनं तत्तेजो विधिमावतं स्वामाविशतभूतानि धारयाम्यमोदसा पुष्णानि सौखि सर्वा सोमो भूत्वारसात्मकम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितं प्राणापानसमायुक्तं पञ्चानित्यं चतुर्विधं सर्वस्य च विदिशक्तिविष्टो अतस्तुतीनानपोहनं च वेदेव सर्वे तमेव विद्यो वेदासुर्वेदेव च द्वामीमो पुरुषो लोके क्षरक्षरेव च क्षरक्षर्वाणि भूतानि पुष्टोऽक्षरौचते भूतमपुरुषोत्तमः कर्माहेतुदाहुः यो लोकत्रयमाविश्य देवतव्यैश्वरं यस्माश्रवत्तोऽहं मोक्षरागतिचोत्तमम् अतोऽस्मि लोके वेदे च तत्र पुरुषोत्तमं यो मामेव सम्पूर्णो जानाति पुरुषोत्तमं स सर्वैः भजति मां सर्वभावेन भारतम् इति गुह्यतमं शास्त्रम् एतम् उक्तज्ञानकम् एतद्वा बुद्धिमानस्य कृतज्ञस्य भारतम् हरि ओम् तस्सदिति श्रीमद्भगवद्गीता सूत्रस्यस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णसंवादे पुरुषोत्तम योग नाम 5 अध्यायः।